ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ पञ्चदश अध्यायो श्रीभगवानुवाच। ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्च ऊर्ध्वं प्रोषिता तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्य इह तथा उपलभ्यते न अन्तो न च आदिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयाः। तमेव चात्तं पुरुषं प्रपद्ये यतो प्रवृत्ति प्रसिता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्तिरमूढा पदम् अव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धं परमं मम। मम एवांशो जीवलोके जीवभूतो सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चयोऽपि उत्क्रामतीश्वरो गृहीत्वा एतानि संजाति वायुर्गन्धानुवाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्ति आत्मना अवस्थितं यतन्तो योऽपि अकृतात्मान् नैनं पश्यन्त चेतसा। यदादित्यगतं तेजो जगतो भासयते अखिलं यच्चन्द्रमसि यच्चग्नौ तत्तेजो विद्धि ममोकम्। गामो अविश्य च भूतानि धारयामो अहमोजसा। पुष्णामि च औषधि सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणोऽपानो समायुक्तः पचामि अन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानम् अपहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदोऽपि एव चाहम्। दावीमो पुरुषो लोके खरश्च अक्षरो एव च। स्खरो सर्वाणि भूतानि कूटस्थ अक्षर उच्यते। उत्तमो पुरुषो तु अन्नो परमात्मा इति उद्धृतः। जो लोकोत्रयमविश्यो बिभर्ति अव्ययो ईश्वरः। यस्मात् स्खरम् ओतीतो अहम् अक्षरात् ओपि च उत्तमः। अतः अस्मि लोके वेदे च प्रथितो पुरुषोत्तमः। जो मामेव असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत। इति गुच्छतामं शस्त्रं
इदम् उक्तं मया नघ एतत् बुद्ध्वा बुद्धिमानः स्यात् कृतकृत्यश्च भारत एतत् बुद्ध्वा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायो। ॐ हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। ॐ श्रीरामकृष्णाय अर्पणमस्तु।